सुनर्वायुपुत्रो महाबल। फाल्गुनसख पिङ्गाक्षोमितविक्रम उदधिक्रमणश्चैव सीताशोकविनाशन। लक्ष्मणं प्राणदाता च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मना। स्वापकाले पठेन्नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। रामेष्टफल्गुनसख पिङ्गाक्षोमितविक्रम उदधिक्रमणश्चैव सीताशोकविनाशन। लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मना। स्वापकाले पठेन्नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। फाल्गुनसख पिङ्गाक्षोमितविक्रम उदधिक्रमणश्चैव सीताशोकविनाशन। लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मना। स्वापकाले पठेन्नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। रामेष्टफल्गुनसख पिङ्गाक्षोमितविक्रम उदधिक्रमणश्चैव सीताशोकविनाशनम्। लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मना। स्वापकाले पठेन्नित्यं यात्राकाले विशेषतः।